इमा गिरा आदित्येभ्यो घृतस्नो सनाद्राजभ्यो जुहवा जुहोमि शृणोतु मित्रो आर्यमा भगो नस्तु विजातो वरुणो दक्षो अंशा इमं स्तोमं सक्रतवो मे अद्य मित्रो आर्यमा वरुणो जुषन्दाः आदित्या सशुचयो धारपूता अवृजिनाः अनवद्याः अरिष्टाः त आदित्या स उरवो गभीराः अदधासो दिप्सन्दो भूत्यक्षाः अन्धः पश्यन्ति वृजिनो तसाधु सर्वं राजेभ्यः परमाचिदन्ति धारयन्त आदित्यासो जगल् था देवा विश्वस्य भुवनस्य गोपाः दीर्घाधियो रक्षमाणाः असुत्यमृतावानश्चयमानाः प्रणानी विद्यामादित्या अवसोवोः अस्य यदर्यमन्भय आचिन्मयो भूः युष्माकं मित्रा वरुणा प्रणीतौ परिश्वभ्रेव दुरिता निवृत्याम् सुगो हि वो अर्यमन्मित्रपन्था अनृक्षरो वरुणसाधुरस्ति तेनादित्या अधिवोचतानो यच्छतानो दुष्परिहन्तु शर्मा पिपर्तु नो अदितिराजपुत्रातिद्वेषां स्यर्यमा सुगेभिः बृहन्मित्रस्य वरुणस्य शर्मोपस्यामपुरुवीरा अरिष्टाः तिस्रो भूमिर्धारयन्त्रीरु तद्यून् त्रीणि व्रता विदथे अन्धरेषाम् ऋतेनादित्या महिवो महित्वं तदर्यमन्वरुणमित्रचारु त्रीरोचनादिव्याधारयन्त हिरण्ययाशुचयो धारपूता अस्वप्नजो अनिमिषाः अदब्धाः उरुशंसा ऋजवे मर्त्यायः त्वं विश्वेषां वरुणासि राजाये च देवाः असुरये च मर्ताः शतं नो राःस्वशरदो विचक्षेष्यामायूंषि सुधितानि पूर्वाः पाक्याचिद्वसवो धीर्याचिद्युष्मानीतो अभयं ज्योतिरस्याम् यो राजेभ्य ऋतनिभ्यो ददाशयं वर्धयन्ति पुष्टयश्च नित्याः सरेवान्याति प्रथमो रथेन वसुधा वा विदथेषु प्रशस्ताः शुचिरपस्सूयवसा अदब्ध उपक्षेति वृत् धवयाः सुवीरा न किष्टं घ्नन्त्यन्दितो न दूराद्य आदित्यानां भवति प्रणीतौ अदिते मित्रवरुणो तमृलयद्वो वयं च कृमा कच्चिदागा उर्वश्यामभयं ज्योतिरिन्द्रमानो दीर्घाः अभिनशन्तमिस्राः उभे अस्मै पीपयतः समीची दिवो वृष्टिं सुभगो नाम पुष्यन् उभाः क्षया वाजयन् याति पृथ्वी
स्वभावार्थौ भवतः साधु अस्मै यावो माया अभिद्रुहे यजत्र पाशा आदित्यारिपवे विचृत्ता अश्वीवता अतियेषं रथेनारिष्टा उरावा शर्मन्थस्यामाः माहं मघोनो वरुणप्रियस्य भूरिदात्मन आविदं शूनमापेः मारायो राजन्थसुयमादवस्थां बृहद्वदेम विदथे सुवीरा